रामकृष्ण हरी. आज आपण श्री गंगा स्तोत्र घेणार आहोत. सर्व विद्यार्थ्यांना प्रथम नमन करतो, वंदन करतो. भक्तीपाशी नित्यतृप्ती, भक्तीपाशी नित्यमुक्ती, भक्तीपाशी भगवत प्राप्ती, माया निवृत्ती, हरिभजने. आवरून या जाने चित्त, ठेविले सतत हरिचरणी, झाली त्याची कार्यसिद्धी, तुटल्या व्याधी जन्मजरा. अनंत संसार समुद्र तार, नौकायिताभ्यां गुरुभक्तिदाभ्यां, वैराग्य साम्राज्यदपूजनाभ्यां, नमो नमः श्री गुरुपादुकाभ्यां, नमो नमः श्री गुरुपादुकाभ्यां, नमो नमः श्री गुरुपादुकाभ्यां. श्री गंगा स्तोत्रम्. देवी सुरेश्वरी भगवती गंगे, त्रिभुवन तारिणी तरल तरंगे, शंकर मौली विहारिणी विमले, मम मतिरास्तां तव पदकमले. भागीरथी सुखदायिनी मातस्तव जलमहिमा निगमे ख्यातः, नाहं जाने तव महिमानं, पाहि कृपामयि मामज्ञानम्. हरिपदपाद्य तरंगिनी गंगे, हिमविधुमुक्ता धवल तरंगे, दूरीकुरु मम दुष्कृतिभारं, कुरु कृपया भवसागरपारम्. तव जलममलं येन निपीतं, परमपदं खलु तेन गृहीतं. मार्तङ्गे त्वयि यो भक्तः किल, तं द्रष्टुं न यमशक्तः. पतितोद्धारिणी जाह्नवी गंगे, खंडितगिरिवरमण्डितभङ्गे. भीष्मजननी हे मुनिवर कन्ये, पतितनिवारिणि त्रिभुवनधन्ये. कल्पलतामिव फलदां लोके, प्रणमति यस्त्वां न पतितशोके. पारावारविहारिणि गंगे, विमुखयुवती कृततरलापाङ्गे. तव चेन्मात्रश्रोतस्नातः, पुनरपि जठरेशोऽपि न जातः. नरकनिवारिणि जाह्नवी गंगे, खलुषविनाशिनि महिमोत्तुङ्गे. पुनरसदङ्गे पुण्यतरङ्गे, जय जय जाह्नवी करुणापाङ्गे. इन्द्रमुकुटमणिराजितचरणे, सुखदे शुभदे भृत्यशरण्य. रोगं शोकं तापं पापं, हर मे भगवति कुमतिकलापम्. त्रिभुवनसारे वसुधाहारे, त्वमसि गतिर्मम खलु संसारे.
अलकानन्दे परमानन्दे कुरु करुणामयि कातरवन्दे तव तटनिकटे यस्य निवासः खलु वैकुण्ठे तस्य निवासः विरमिह नीरेकमठो मीनः किं वा तीरे शरटक्षिणः अथवा स्वपचो मलिनो दीनस्तव न हि दूरे नृपति कुलीनः भो भुवनेश्वरि पुण्यधन्ये देवि द्रवमयि मुनिवरकन्ये गङ्गास्तव मिममलं नित्यं पठति नरो यस जयति सत्यम् येषां हृदय गङ्गा भक्तिस्तेषां भगवति सदा सुखमुक्तिः मधुराकान्ता पज्झटिकाभिः परमानन्दकलितललिताभिः गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं शङ्करसेवकशङ्कररचितं पठति सुखी स्तव इति च समाप्तः इति श्रीमच्छङ्कराचार्य विरचितं गङ्गास्तोत्रं सम्पूर्णम् श्री गंगा माता की जय। भगवान शंकराचार्य की जय।